सप्तन सर्ग सुसंधम तो भरत लक्ष्मण क्रोधमूर्छित रामस्तु परे साथ वचनम चेदमब्रवी कि्यमसेवासचर्माण महाबले मोत्साहे भरते स्वयमागते पितुः सत्यं प्रतिश्रुत्य हत्वा भरतमाहवे किं करिष्यामि राज्येन सापवादेन लक्ष्मण यद्रव्यं बान्धवानां वा मित्राणाम्ब क्षये भवेत् नाहं तत्प्रति गृह्णीयाम् भक्ष्यान्विषकृतानिव धर्ममर्थम् च कामम् च पृथिवीम् चापि लक्ष्मण इच्छामि भवतामर्थे ये तत्प्रति शृणोमि ते भ्रातॄणाम् सङ्ग्रहार्थम् च चा सुखार्थं चापि लक्ष्मण राज्यमप्यहमिच्छामि सत्येनायुधमालभे नेयं मम महि सौम्यदुर्लभासागराम्बरा महि च यमधर्मेण शक्रत्वमपि लक्ष्मण यद्विना भरतं त्वां च शत्रुघ्नम् वापि मानद भवेन्मम सुखं किञ्चिद्भस्मतत्कुरुतां शिखी मन्येऽहमागतो योध्यां भरतो भ्रातृवत्सलः मम प्राणैः प्रियतरः कुलधर्ममनुस्मरन् श्रुत्वा प्रव्राजितम् मां हि जटावल्कलधारिणम् जानक्यसहितम् वीर त्वया च पुरुषोत्तम स्नेहेनाक्रान्तहृदयः शोकेनाकुलितेन्द्रियः द्रष्टुमभ्यागतो ह्येष भरतो नान्यथागतः अम्बां अम्बाम् च कैकयीमृश्य भरतश्च प्रियं वदन् प्रसाद्य पितरं श्रीमान् राज्यं मे दातुमागतः प्राप्तकालं यतेषोऽस्मान् भरतो द्रष्टुमर्हति अस्मासु मनसाप्येष नाहितं किञ्चिदाचरेत् विप्रियं कृतपूर्वं ते भरतेन कदा किम् ईदृशं वा भयं तेद्य भरतं यद्विशङ्कसे न हि ते निष्ठुरं वाच्य भरतो नाप्रियं वचः अहं ह्यप्रियमुक्तस्यां भरतस्याप्रिये कृते कथं नो पुत्रापितरं हन्युक्कस्यां चिदाप भ्राता वा भ्रातरं हन्यात् मित्रे प्राणमात्मनः यदि राज्यस्य स्वं इमां वाचं प्रभाषसे वक्ष्यामि भरतं दृष्ट्वा राज्यमस्मै प्रदीयताम् उच्यमानो हि भरतो मया तद्वचः राज्यमस्मै प्रयच्छेते बाढमित्येव मंस्यते तथोक्तो धर्मशीलेन भ्रात्रा तस्य हिते रतः लक्ष्मणप्रविवेशेव स्वाणि गात्राणि लज्जया तद्वाक्यं लक्ष्मणः श्रुत्वा व्रीडितप्रत्युवाचः त्वां मन्ये द्रष्टुमायातः पिता दशरथस्वयं व्रीडितम् लक्ष्मणं दृष्ट्वा राघवप्रत्युवाचः एष मन्ये महाबाहोरिह अस्मान् द्रष्टुमागतः अथवा नो ध्रुवम् मन्ये मन्यमानसुकोचितौ वनवासमनुध्याय गृहाय प्रतिनेष्यति इमां चाप्येष वैदेहीमत्यन्तसुखसेविनीं मिता मे राघव श्रीमान् वनादाय यास्यति एतौ तौ सम्प्रकाशे गोत्रवन्तौ मनोरमौ वायुवेगसमो वीरो जवनोतुरघोत्तमो स एष सुमहाकायः कम्पते वाहिनीमुखे नागशत्रुञ्जयो नाम वृद्धस्तात्तस्य धीमतः न तु पश्यामि तच्छत्रम् पाण्डुरम् लोकविश्रुतम् महाभाग संशयो भवतीह मे वृक्षाग्राधवरोहत्वं कुरु लक्ष्मणमध्वचः इत्येव रामो धर्मात्मा सौमित्रीं तमोवाचः अवतीर्यतो सालाग्रात्तस्मात् स समितिञ्जयः लक्ष्मणप्राञ्जलिर्भूत्वा तस्तौ रामस्य पार्श्वतः भरतेनात् सन्दिष्टा सम्मर्दो न भवेदिति समन्तात् तस्य शैलस्य सेनावासमकल्पयत् अध अध्यधमिक्ष् वाकोचमौर्योजनम् पर्वतस्यः पार्श्वे न्यवशितावृत्य गजवाजिनराकुला सा चित्रकोटे भरतेन सेना पुरस्कृत्य पुरस्कृत्यभिधूय धर्मं दर्पम् प्रसादनार्थं रघुनन्दनस्य विरोचते नीतिमता प्रणीता इशे श्रीमद्रायणे वाकियादि का्ये अयोध्या सप्तति सर्गः